ॐ यो वैतां ब्रह्मणा वेदामृतेनामृतां पुरीं तस्मै ब्रह्मणे ब्रह्माणायुक्तेऽग्निं प्रजान्तवो आगतेनैवैनं प्रणयति ब्राह्मणः ऋषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधिः ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्नास्तीलङ्कीर्तये देवताभ्येव देवताः प्रीणाति पर्याप्यानन्तरायाय सर्वस्तोमोदियात्म उत्तमः भवति सर्वस्याप्ते सर्वस्य इत्ते सर्वमेव तेनाप्नोति सर्वं जयति एता असदन्नसदन्नेता एता असदन् सुकृतस्य सुकृतस्यासदन्नेता एता असदन् सुकृतस्य असदन् सुकृतस्य सुकृतस्यासदन्नसदन् सुकृतस्य लोके लोके सुकृतस्यासदन्नसदन् सुकृतस्य लोके सुकृतस्य लोके लोके सुकृतस्य सुकृतस्य लोके तास्ता लोके सुकृतस्य सुकृतस्य लोके ताः सुकृतस्येतिषु कृतस्य लोके तास्ता लोके लोके ता विष्णो विष्णो ता लोके लोके ता विष्णो विष्णो तास्ता विष्णो पाहि पाहि विष्णो तास्ता विष्णो पाहि विष्णो पाहि पाहि विष्णो विष्णो पाहि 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 विष्णो विष्णो पाहि पाहि विष्णो इति विष्णो पाहि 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 यज्ञं यज्ञं पाहि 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 यज्ञं पाहि यज्ञं यज्ञं पाहि पाहि यज्ञं पाहि पाहि यज्ञं पाहि पाहि यज्ञं पाहि यज्ञं पाहि पाहि यज्ञं यज्ञं पाहि यज्ञवतिं यज्ञवतिं पाहि यज्ञं यज्ञं पाहि यज्ञवतिं पाहि यज्ञवतिं यज्ञवतिं पाहि पाहि यज्ञवतिं पाहि पाहि यज्ञवतिं पाहि पाहि यज्ञवतिं पाहि यज्ञवतिं पाहि पाहि यज्ञवतिं यज्ञवतिं